अथ श्री भागवत पुराणांतर्गत श्री नारायण कवचम ओम हरिर्विदध्यान् मम सर्वरक्षाम् न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरारिचर्मासि गदेषु चाप पाशान्दधानोष्टगुणष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटु वामनो व्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादिषु प्रभुः पायान्नृसिंहोऽसुरयूथपारिः विमुञ्चतो यस्य महाट्टहासम् दिशो विने दुर्न्यपतंश्च गर्भाः रक्षत्वसौ माध्वनि यज्ञकल्पः स्वदंश्त्रयो नीतधरो वराहः रामोद्रिकूटेश्वथ विप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारोऽवतु कामदेवात् धयशीर्षा मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयाद्वृषभो निर्जितात्मा यज्ञश्च लोकादवताज्जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवानप्रबोधात् बुद्धस्तुपाषण्डगणप्रमादात् कल्किः कले कालमलात् प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरव्याद् गोविन्द आसङ्गवमात्तवेणुः नारायणः प्राह्न उदात्तशक्तिर्मध्यन्दिने विष्णुररिन्द्रपाणिः देवो पराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्द्ररात्रे निशीथ एकोवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसि धरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमी भ्रमत्समन्ताद्भगवत्प्रयुक्तम् दन्धग्धिदन्धक्त्यरिसैन्यमाशु कक्षं यथा वातसखोहुताशः गदेशनिस्पर्शनविस्फुलिङ्गे निष्पिण्डि निष्पिण्ड्यजितप्रियासि कुष्माण्डवैनायक यक्षरक्षो भूतग्रहांश्चूर्णय चूर्णयारीन् त्वं यातु धानप्रमथप्रेतमातर्पिशाच विप्रग्रहघोरदृष्टीन् दरेन्द्रविद्रावय कृष्णपूरितो
भीमस्वनोरेहृदयानि कंपयन् त्वं तिग्मधारासिवरारिसैन्यम् ईश प्रयुक्तो मम छिन्धि छिन्धि चक्षुंषि चर्मञ्छत चन्द्रच्छादय द्विषामघो नानहर पापचक्षुषां यन्नो भयं ग्रहेभ्यो भूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रिभ्यो भूतेभ्यो मोभ्य एव च सर्वान्येतानि भगवन् नामरूपानुकीर्तनात् प्रयान्तु संक्षयं सद्यो येन श्रेयप्रतीपकाः गरुडो भगवान् स्तोत्र स्थोभश्चन्दोमय प्रभुः रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्षेणस्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानि नः बुद्धिन्द्रियमनःप्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु नासमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितस्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिस्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैस्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षु दिक्षूर्ध्वमदः समन्तात् अन्तर्बहिर्भगवान्नारसिंहः प्रहापयल्लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः हरे कृष्णा हरे कृष्णा कृष्ण कृष्ण हरे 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 राम हरे राम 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 हरे हरे।